ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 53तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 53 पाठे तत्र अस्माभिः सर्वादौ युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ नैव इतः अपि पूर्वम् अनुदात्तं सर्वमपादादौ इत्यत्र अपादादौ इति दलप्रयोजनकथनवेलायां यदुदाहरणं तत्र मूले उक्तं वेदैरशेषैः संवेद्योऽस्मान् कृष्णः सर्वदा वतु इत्यत्र यत् कैश्चित् प्रत्युदाह्रियते यत् युष्मान् रक्षतु गोविन्दः अस्मान् कृष्णः सर्वदा वतु इति तत्प्रत्युदाहरणं नोचितं। कुतः इति चेत् युष्मान् इत्यस्य पदात् परत्वाभावात् भवति। पदात् परत्वाभावः भवति इति कृत्वा आदेशस्य प्राप्तिरेव तत्र न भवति। तस्मिन्नेव पद्ये अस्मान् इति यत् पठितं तस्य तु पदात् परत्वे अपि समानवाक्यस्थपदात् परत्वाभावात् भवति। प्रकृते नाम समानवाक्यत्वम् एव अपेक्षितं। तत्र एव एते आदेशाः अथवा एतेषाम् आदेशानां कृते यानि निमित्तानि उक्तानि तेषां च निमित्तानां तत्र अन्तर्भावः अपेक्षितः इति विचार्य ततः परं तत्र युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ इत्येतस्मिन् सूत्रे तत्र तत्र स्थग्रहणं कुतः इति तत्र षष्ठी चतुर्थी द्वितीयास्थयोः इत्यत्र स्थग्रहणं कुतः इति चेत् तत्र उक्तं स्थग्रहणात् श्रूयमाणविभक्तिकयोः एव इति। नाम यत्र साक्षात् युष्मदस्मदोः अन्ते विभक्तिः श्रूयमाणा वर्तते तयोः स्थाने एव तत्र तन्नाम एते आदेशाः भवन्ति इति एतद् वक्तुं तत्र स्थग्रहणं कृतं वर्तते। यत्र तु साक्षात् विभक्तिश्रवणं न भवति तत्र तु एते आदेशाः न भवन्ति। यथा इति युष्मत्पुत्रो ब्रवीति इत्यस्मत्पुत्रो ब्रवीति नाम आवयोः पुत्रः युवयोः पुत्रः आवयोः च पुत्रः ब्रवीति इति तत्र विग्रहः भवति। तत्र अनयोः स्थाने तदेव नाम नौ वां नौ इत्येतौ आदेशौ न भवतः। यतोहि अत्र युष्मदस्मत्शब्दः प्रयुक्तः युष्मदस्मत्शब्दौ अत्र दृश्यते तथापि विभक्तिसहिततया उभयोः दर्शनम् अत्र न जायमानं वर्तते इति समीचीनं। तदनन्तरम् अस्माभिः तत्र वार्तिकमेकं पठितम्। अग्रे वार्तिकं च इत्थं पठितं समानवाक्ये निगहात् युष्मदस्मदादेशाः वक्तव्याः इति। तस्य अर्थः तत्रैव दृष्टः। नाम एते अनुदात्तत्वेन नाम अनुदात्तयुष्मदस्मदादेशाः ये केऽपि अस्माभिः पठिताः नौ वां वस्नस् इत्यादयः वां नौ वस्नस् इत्यादयः अथवा ते मे इति अपि तत्र ते आदेशाः समानवाक्ये एव यदा निमित्तं निमित्ती च भवति तदा एव तत्र वक्तव्याः अन्यथा न। तत्रैव इदमपि स्पष्टीकृतं यत् किं नाम वाक्यं वाक्यस्य तत्र लक्षणं किं भवति
इति चेत् तत्र उक्तम् एकतिङ् वाक्यं नाम वाक्यं नाम एकतिङ् नाम एकः एव तिङ् यस्य इति। तत्र प्रत्युदाहरणचर्चा अस्माभिः कृता। तेनेह न ओदनं पच तव भविष्यति इति। प्रकृते पृथक् पृथक् वाक्यद्वयं वर्तते। ओदनं पच इति पृथक् एकं वाक्यं वर्तते। तत्र पच इति एकं तिङन्तं वर्तते। तव भविष्यति इत्यत्र च तिङन्तान्तरं वर्तते भविष्यति इति। अतः वाक्यद्वयमिदं पृथक् पृथक् वर्तते इति कृत्वा तव इत्येतस्य स्थाने तत्र तन्नाम ते इति आदेशः अपि न भवति इति। तत्र समानवाक्यत्वं नास्ति, नाम अखण्डवाक्यत्वं नास्ति, वाक्यद्वयत्वं तत्र अस्ति। अतः कारणात् अतः तत्र अयं सिद्धान्तः अस्माभिः ज्ञातः। तत्र एकतिङ् वाक्यम् इत्येतस्मिन् विषये एव अस्माभिः अत्र अग्रे अपि पठ्यमानं वर्तते। तत्र 53तमः पाठः यः अस्माकं प्रवृत्तः तस्य अन्ते गतपाठे व्याख्यायाः पङ्क्तयः इत्थम् आसन्। एकतिङ् यस्य इति विग्रहः इदञ्च वाक्यलक्षणम् एतच्छास्त्रोपयोगी एव तेन पश्य मृगो धावति इत्यादौ नाव्याप्तिरिति समर्थसूत्रे भाष्ये स्पष्टम्। एवं खलु तत्र पश्य मृगो धावति इत्यत्र विचारमाश्रित्य अस्माभिः तत्त्वबोधिन्यामपि केचन प्रौढाः विचाराः श्रुताः। यथा शक्यं यावत् शक्यं तत्र स्पष्टतायै यत्नः कृतः। मूलं तु अस्माभिः दृष्टमेव, अग्रे उक्तं व्याख्यात्रा ओदनमिति तत्र यद् प्रत्युदाहृतम् ओदनं पच तव भविष्यति। एवं खलु सूत्राणां प्रत्युदाहरणं, परन्तु वार्तिकस्य तु तद् उदाहरणमेव। किम् ओदनं पच इत्येकं वाक्यं, तव भविष्यतीति अपरं वाक्यं, ततश्च तव युष्मच्छब्दस्य भिन्नवाक्यपदस्थत्वात् पदातपरत्वान्नादेशः इति भावः इति। पदातपरत्वात् तत्र आदेशो न भवति इति तत्र भावः विवक्षितः भवति इति, अथवा एषा व्यवस्था तत्र भवति इत्यर्थः। समीचीनम्। एवञ्च एतावान् विषयः अस्माभिः गते पाठे स्पृष्टः। अयञ्च तत्र अस्माकं क्रमे 53तमः पाठः अस्य हलन्तपुल्लिङ्गप्रकरणस्य प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 54तमः पाठः अथवा 54तमः पाठः अग्रे आरब्धः भवति। अस्मिन् पाठे तदेव एकतिङ् वाक्यम् इत्यत्र व्याख्यायाम् अथवा मूले यः विचारः जायमानः वर्तते तं विचारं पुरस्कृत्य वयम् अग्रे अधुना पठामः। मित्राणि, व्याख्याता मूलं प्रति इङ्गितं करोति, कथयति शालीनामिति। तत्र मूले उक्तवान् खलु इह तु स्यादेव, नाम अत्र तु भवत्येव। पश्यन्तु मूले शालीनां ते ओदनं दास्यामि इति। शालीनां कोऽर्थः? व्रीहीणां। व्रीहिः अर्थात् यस्मात् तण्डुलः लभ्यते, एवं खलु। कथयति प्रकृतिविकारभावे षष्ठी इति। नाम प्रकृतिभावविकारार्था षष्ठी वर्तते। तां षष्ठीं च वयं कारकप्रकरणे स्फुटीकरिष्यामः, तत्र ज्ञास्यते। उदाहरणं पश्यामः। अत्र यद् उक्तम् उदाहरणं शालीनां ते ओदनं दास्यामि इति, अत्र वस्तुतः वाक्यस्य अर्थः कः? नाम तत्र शालयः इमे वर्तन्ते, एभ्यः
तण्डुलाः मया पृथक् कृताः, एतेषां तण्डुलानां मया ओदनः निर्मितः, सोऽयम् ओदनः तव कृते अहं दास्यामि इति भावः। इति तत्र अस्माभिः पठितं। ततश्च तत्र तन्नाम प्रकृते एकमेव वाक्यम् अस्ति। प्रकृते वाक्ये एकमेव तिङन्तं पदं दृश्यते। किं? दास्यामि। एकतिङ्वाक्यम् इति यद् लक्षणम् अस्माभिः पठितं वाक्यशास्त्रस्य वाक्यस्य वार्तिकशास्त्रानुसारेण अथवा वार्तिकद्वारा तस्य लक्षणस्य अत्र घटनम् अथवा सङ्घटनं भवति। अतः अत्र तव इत्यस्य स्थाने ते इति आदेशः भवत्येव। एवं खलु? अतः तत्र नाम एवं रीत्या अत्र ते इति आदेशः भवितुम् अर्हति वस्तुतः। आम्, ते इति षष्ठी न चतुर्थी, चतुर्थ्यामपि ते इति आदेशः भवति खलु। ते मया वेकवचने, एवं खलु। षष्ठी चतुर्थी द्वितीयास्थयोः इति तत्रापि अनुवर्तते। अतः चतुर्थ्यां यतोहि दानप्रसङ्गः, यद्यपि षष्ठी अपि तत्र सङ्गच्छेद, कथं सङ्गच्छेद तद्वयम् अग्रे पठिष्यामः। तत्र कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव इत्युच्यते। तद् वयम् अग्रे द्रक्ष्यामः सम्यक्। ततः अग्रे उच्यते एते वान्नावादय इति। अग्रे पुनः एकं वार्तिकं वर्तते, विशिष्टं वार्तिकं वर्तते। ये केऽपि आदेशाः अस्माभिः एतावता पठिताः वर्तन्ते, तेषाम् आदेशानां तत्र कश्चन अर्थविशेषः यः वर्तते, यद्यपि अर्थस्तु स्पष्टः एव, परन्तु कस्मिंश्चित् अर्थविशेषे ते विकल्पेन भवन्ति इति एतदर्थम् अग्रे अस्माभिः वार्तिकं पठ्यमानं वर्तते। तत्र उक्तं वार्तिकम् एवम् अस्ति। एते वान्नावादयः आदेशाः अन्वादेशे वा वक्तव्याः। मूले तु तदेव सन्धिकार्यं विधाय, नाम तत्र विसर्गः न श्रूयते। तत्र तु एते वान्नादय आदेशा अनन्वादेशे वा वक्तव्याः। वान्नादयः इत्यत्र वस्तुतः शाकल्यलोपः, वा आदेशाः इत्यत्रापि शाकल्यलोपः अस्ति। अतः विसर्गश्रवणं न जायते। भवतु, नाम एतत्तु वयं जानीमः। अधुना अयं सन्धिकार्यविषयः अस्माकं सामान्यः अस्ति। वयं तथा सर्वं पठित्वा पुनः पुनः च तादृशान् प्रयोगान् श्रुत्वा एतावत्पर्यन्तं प्राप्ताः स्मः। समीचीनम्। आं, तर्हि तत्र उच्यते नाम वार्तिकस्य अर्थः स्पष्टः एव अस्ति। नाम एतावत् पर्यन्तं वान्नादयः ये आदेशाः अस्माभिः पठिताः चतुस्सूत्र्यः, ते अन्वादेशश्च कः भवति इति वयं स्मरामः, जानीमः। एवं खलु? किञ्चित् कार्यम् उपात्तुं, किञ्चित् कार्यं विधातुम् उपात्तस्य पुनरुपादानम् अन्वादेशः इति। इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ द्वितीयाटौ स्वेनः इति सूत्रपठनवेलायाम् अस्माभिः पठितम्।
एवं खलु अनेन व्याकरणम् अधीतम् एनं छन्दोऽध्यापय इत्यादीनि उदाहरणानि तत्र दृष्टानि। अतः अन्वादेशविषयः न अस्माकं कृते नूतनः। अन्वादेशशब्दस्य अर्थमपि वयं जानीमः। अतः प्रकृतिवार्तिकस्य अर्थकरणं न तथा क्लेशाय स्यात्। अतः वार्तिकस्य अर्थः सरलः अस्ति। अधुना वानादयः एते ये आदेशाः वर्तन्ते ते अनन्वादेशे, अन्वादेशः नास्ति अत्र उच्यमानः, अनन्वादेशे नाम यत्र अन्वादेशः नास्ति तत्र वा वक्तव्यः, नाम विकल्पेन वक्तव्यः। यत्र तु अन्वादेशः वर्तते तत्र तु एते भविष्यन्त्येव। एवं खलु अन्वादेशः, यतोहि तत्र अवधानेन द्रष्टव्यम्। अन्वादेशः इति न उक्तम् अस्ति, अन्वादेशे इति न उक्तम् अस्ति, अनन्वादेशे इत्युक्तम् अस्ति। न अन्वादेशे, अनन्वादेशे इत्येव तत्र उक्तम् अस्ति। एवं खलु वा वक्तव्याः नाम विकल्पेन एते वक्तव्याः इति। सम्यक् अग्रे उच्यते। तदेव मूले एव कथयन् अस्ति। अन्वादेशे तु नित्यं स्युः। अन्वादेशः यत्र अस्ति, अन्वादेशश्च पूर्वं पठितः अस्ति इति मया स्मारितमेव, तत्र तु नित्यतया भवन्ति। वार्तिकमिदं कथयति व्याख्याता। इदञ्च सपूर्वायाः इति सूत्रे भाष्ये स्थितं नाम इदं वचनम् अपि भाष्यानुसारमेव मया अत्र उच्यमानं वर्तते। सपूर्वायाः प्रथमाया विभाषा इति। इदं च सूत्रम् अस्माभिः अचिरेण अत्र एव प्रकरणे अग्रे पठिष्यते। अविद्यमानवद्भावप्रसङ्गे अग्रे पठिष्यते। अस्तु, तत्सूत्रं यदा पठिष्यते तदा पठिष्यते, परन्तु इदं वचनं नाम एते वानादयः आदेशाः अनन्वादेशे वा वक्तव्याः। नाम सर्वत्र तु अन्वादेशः एव भवति इति तु नास्ति खलु। अनन्वादेशत्वेनापि अस्माभिः पदानि प्रयुज्यन्ते खलु। अतः यत्र अन्वादेशः नास्ति तदा धैर्येण विकल्पेन एतयोः प्रयोगः कर्तुं शक्यते, एतेषाम् आदेशानां विधानं कर्तुं शक्यते। एते आदेशाः नित्यतया एव भवन्ति इति तु नास्ति। एवं खलु। ततः तत्र अग्रे कथयति। तत्र धातेति मूले नाम उदाहरति। धाता ते भक्तोऽस्ति, धाता तव भक्तोऽस्ति इति वा। वाक्यद्वयं वर्तते। एवं खलु। कथयति महादेवं प्रति वचनमेतत्। एवं खलु। तत्र पौराणिकप्रसङ्गानुसारं महादेवः नाम शिवः कैलासस्य राजा, धाता अर्थात् ब्रह्मणः कृतेपि उच्यते। एवं खलु। तर्हि महादेवं प्रति कश्चन कथयन्नस्ति, धाता ते भक्तः अस्ति। अत्र अन्वादेशः नास्ति, अनन्वादेशः वर्तते। अर्थात् तदेव किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरविधानाय पुनरुपादानम् अन्वादेशः इति यद् अन्वादेशलक्षणम् अस्माभिः पठितं तस्य अत्र सङ्गतिरेव नास्ति। एवं खलु।
अतः उच्यते महादेवं प्रति वचनमेतत् नाम इदं वचनं महादेवं प्रति वर्तते कथयति। आम् तर्हि पश्यन्तु विकल्पेन प्रकृते ते इति आदेशः तव इत्यस्य स्थाने दृश्यते, अतः वयं धाता ते भक्तोऽस्ति इत्यपि प्रयोक्तुं शक्नुमः ते मया वेकवचनस्य इत्यनेन। धाता तव भक्तोऽस्ति इति वा धाता तव भक्तः अस्ति इत्यपि तत्र प्रयोक्तुं शक्नुमः, एवं खलु। परन्तु यत्र तु अन्वादेशः वर्तते तत्र तु नित्यतया इति आदेशाः भवन्त्येव। अन्वादेशः यत्र नास्ति तत्रत्यः अयं विषयः उक्तः, यत्र अन्वादेशः नास्ति तत्र तु नित्यतया एते आदेशाः भवन्ति, एवं खलु। तत्र उक्तम् अग्रे अन्वादेशे तु नित्यम् इत्यस्य उदाहरणमाह। किं तस्मै ते नम इति वेति मूले पश्यन्तु। तस्मै ते नमः इत्येव तत्र नाम तस्मै ते नमः इत्युच्यते। नाम तत्र प्रकृते अन्वादेशः वर्तते, तदेव कथेन अस्ति यत्र यः नाम अन्वादेशः कथं भवितुमर्हति तस्य बोधनं कुर्वन्नस्ति व्याख्याता। पश्यामः अत्र यः अग्निः हव्यवाट्, यः इन्द्रो वज्रबाहुः इत्यादि पूर्ववाक्यं द्रष्टव्यं। नाम एतावदेव वाक्यं नास्ति अत्र पूर्वं वाक्यम् इतोपि वर्तते क्वचित् वैदिकप्रसङ्गे यः अथवा वैदिकयागप्रसङ्गे यागादिप्रसङ्गे यः अग्निः हव्यवाट् यः इन्द्रो वज्रबाहुः ततः योजनीयं किं तस्मै ते नमः इत्येव, नाम इत्येव तत्र प्रयोक्तव्यं। कथयति एवञ्च किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं बोधयितुं पुनरुपादानात् अन्वादेशोऽयमिति तत्र नित्यः एव आदेशः इति भावः। नाम तत्र ते इति यः आदेशः वर्तते सः नित्यतयैव भवति। यतोहि प्राक्तनं वाक्यं किं यो यः अग्निः हव्यवाट् यः इन्द्रः वज्रबाहुः तस्मै ते नमः। इदानीम् अत्र ते इति यः वर्तते सः अपि वस्तुतः चतुर्थ्यन्तस्य तस्मै इत्यस्य स्थाने जातः वर्तते आदेशः। तत्ते नमः इति उच्यते। कुतः? यतोहि अन्वादेशः अत्र वर्तते, अतः एवं खलु। तत्र योग्निर्हव्यवाड् य इन्द्रो वज्रबाहुः कस्यचित् छन्दसः एव अयं पादविशेषः वर्तते वा इति भाति। 12 स्वराक्षराणि यस्मिन् छन्दसि भवेयुः तच्छन्दः द्रष्टव्यम्। ततः अग्रे तृतीयपादादारभ्य प्रायः तस्मै ते नमः इति तत्र तस्य श्लोकस्य अथवा तस्य पद्यस्य अथवा मन्त्रस्य अंशः स्यात्। अत एव तस्मै इत्यस्य नाम प्रथमतया तस्मै इति यद्दृश्यते तस्य स्थाने ते इति आदेशः न जातः। कुतः? पदात् परत्वाभावात्। परन्तु द्वितीयः यः तस्मै तस्य स्थाने तु अत्र ते इति भवितुम् अर्हेत् एव मानव। अतः तत्र तु तस्य स्थाने नाम अन्वादेशः अयं विषयः अन्वादेशविषयः अत्र वर्तते इति कृत्वा तस्य स्थाने तु नित्यतया एव ते इति आदेशः वक्तव्यः।
तस्मै तस्मै नम इत्येव इति वक्तुं न शक्येत। एवं खलु। अतः प्रकृते अन्वादेशत्वात् नाम अन्वादेशत्वे सति नित्यतया एव ते इति आदेशः तस्मै इत्यस्य स्थाने कर्तव्यः एव इति। एवं खलु। इत्यस्ति कश्चन विशेषः अस्य वार्तिकस्य। कस्य? एतेवान्नावादयः आदेशाः अनन्वादेशे वा वक्तव्याः, नाम विकल्पेन वक्तव्याः इति। सम्यक्। ततः परं तत्र अग्रे सूत्रं पठनीयं वर्तते अस्माभिः। सूत्रं वर्तते न च वा हैव युक्ते इति। आष्टमिकमिदं सूत्रम्, अर्थात् अष्टमाध्याये इदं सूत्रं भवति। तत्र सूत्रस्य पदच्छेदः सर्वादौ ज्ञेयः। तत्र प्रथमं पदं भवति न इति, अव्ययम् इदं भवति। चवाहैव युक्ते इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः। तत्र एकवचनान्तं भवति। तत्र विग्रहः कथम् इति चेत् चश्च वाश्च हश्च अहश्च एवश्च तत्र चवाहैवाह इतरेतरयोगद्वन्द्वसमासः भवति। चवाहैव चहाह वै चह क्षन्तव्यः चवाहैवैः युक्तं चवाहैव युक्तं। सम्यक्। अत्र तृतीयः समासः, तृतीयः तत्पुरुषसमासः। सम्यक्। तस्मिन् चवाहैव युक्ते एवं तत्र सप्तम्यन्ततया इदं पदं ज्ञेयम्। सम्यक्। ततः तत्र प्रकृते कः कः विशेषः वर्तते, किं किम् अनुवर्तते, तत्सर्वं द्रष्टव्यम्। प्रकृते युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्मान्नावौ इत्यस्मात् युष्मदस्मदोः इत्यनुवर्तते। षष्ठी चतुर्थी द्वितीयास्थयोः इत्यस्य च अनुवर्तनं लभ्यते। ततः सूत्रार्थः ज्ञेयः, वक्ष्यते, मूले वक्ष्यते। परन्तु अत्र सूत्रार्थे विद्यमानानि यानि पदानि तत्रापि विशेषेण समस्तपदं यद्दृष्टं तत्र केषाञ्चन अव्ययानां विषये अर्थनिर्णयः कर्तव्यः वर्तते। व्याख्याता तत्र कथयति च इति अव्ययं समुच्चये, नाम इमानि सर्वाणि अपि अव्ययानि एव अत्र परिगणितानि वर्तन्ते। एवं खलु। च वा अह च वा ह अथवा ह अस्ति वा न वा इति विचारणीयमस्ति। अह एव एतानि पञ्चानि अत्र नाम पञ्चषाणि अत्र अव्ययानि अत्र परिगणितानि वर्तन्ते। पञ्च एव वर्तन्ते। अस्तु। कथयति व्याख्याता च इति अव्ययं समुच्चये। एवं खलु।
च इत्यस्य अर्थः समुच्चयोऽपि वर्तते, समुच्चयार्थः अत्र स्वीक्रियते। अन्येपि अर्थाः नाम शास्त्रदृष्ट्या व्याकरणशास्त्रानुसारम् अन्येपि अर्थाः चकारस्य वर्तन्ते, ते चार्थे द्वन्द्वः इत्यत्र पठिष्यन्ते अस्माभिः। सम्यक्। अग्रे कथयति, वा इति विकल्पे नाम तत्र वा इति अव्ययं तु विकल्पार्थे भवति। अग्रे उच्यते हा इति अद्भुते, अह इति खेदे, एव इति अवधारणे, एतेषां द्वन्द्वः अत्र वर्तते। तत्र हा इति अद्भुते इति व्याख्यात्र यदुक्तं तत्र मोतीलाल बनारसीदास इत्यतः प्रकाशिते पुस्तके सम्पादकः पादटिप्पण्यां लिखति, तदेकवारं पश्यामः। किं कथयति, ह इत्युचितं, हा इत्यद्भुते इति त्वपपाठः प्रतिभाति। नाम ह इत्येव वक्तव्यं, हा इति अद्भुते तु बालमनोरमायां पाठः सम्यक् नास्ति, अपपाठः सः। कथयति चादिपञ्चके हा निपातस्य क्वापि अदर्शनात्। नाम चादिगणे तत्र चादयः ये पञ्च वर्तन्ते, तत्र हा इति निपातनस्य क्वापि दर्शनं न भवति। कथयति हा विषाद शुगर्तिषु इति कोशात् तस्य अद्भुते अर्थे अप्रसिद्धेः। काशिकादिषु नाम काशिका इत्यादिषु ग्रन्थेषु ह निपातस्यैव उदाहृतत्वाच्च इति। अत्र हा इति न स्वीकर्तव्यं, ह इत्येव स्वीकर्तव्यं। ह इति तु भिन्नः निपातः वर्तते, तस्य अर्थोऽपि भिन्नः वर्तते, स च अन्यत्र उक्तः वर्तते। सम्यक्। ततः तत्र नाम इति सम्पादकस्य टिप्पणी, पादटिप्पणी विचारः। वयं मूलं प्रति आगच्छामः, व्याख्यानं प्रति अपि आगच्छामः। कथयति युक्त इति भावे क्तः इति। युज इति धातोः क्तप्रत्ययः भावे प्रयुक्तः वर्तते। कथयति तदाह चादिपञ्चकयोगे इति। सूत्रार्थं पश्यामः। मूले चादिपञ्चकयोगे नैते आदेशाः स्युः। नाम चादिपञ्चकयोगे एते आदेशाः न भवन्ति इति। अग्रे कथयति हरिस्त्वां मां च रक्षतु, कथं त्वां मां वा न रक्षेत् इत्यादि। एते व्याख्याता तत्रापि कथयति, नाम आदौ कथयति पञ्चकयोगे, नाम चादिपञ्चकयोगे कथयति पञ्चानाम् अन्यतमेन योगे इत्यर्थः। नाम युगपत् सर्वेषां योगः अपेक्षितः इति नास्ति। तद्वाक्ये अनयोः अन्यतमस्य योगः, अन्यतमेन योगः। कस्मिंश्चित् वाक्ये एकेन, अपरस्मिन् वाक्ये अपरेण इत्येवं रीत्या। कथयति पञ्चानाम् अन्यतमेन योगे इत्यर्थः। अग्रे कथयति एते इति नाम वानावादयः, ये आदेशाः अस्माभिः पूर्वं चतुस्सूत्र्या पठिताः। अग्रे कथयति युष्मदस्मदोः षष्ठी इत्यादिसूत्रेभ्यः तदनुवृत्तेः इति भावः। तदेव चतुसूत्र्या ये आदेशाः पठिताः इति भावः।
तदेव एते नाम एते आदेशाः न एते आदेशाः एते के तदेव युष्मदस्मदौ षष्ठी चतुर्थी द्वितीया स्थयोर्मानावौ इत्यत्र ये आदेशाः पठिताः तेन भवन्ति यदा एतैः योगः कृतः भवति चादिभिः एवं खलु कथयति तद् एकम् उदाहरणं मूले प्रदत्तं खलु हरिस्त्वां मां च रक्षतु तत्र चकारेण योगः वर्तते वाक्ये समानं वाक्यमपि अस्ति एकतिङ् वाक्यमिति लक्षणं पुरस्कृत्य तत्र वाक्यत्वमपि वक्तुं शक्नुमः तथापि चेन योगः वर्तते नाम चकारेण योगः वर्तते इति कृत्वा तत्र त्वां माम् इत्यनयोः स्थाने त्वामा इति एतौ आदेशौ न भवतः त्वामौ द्वितीयायाः इत्यनेन अग्रे उच्यते कथं त्वां मां वा न रक्षेत् नाम हरिः त्वां मां वा न रक्षेत् इति कथम् एवं कथं वा भवितुमर्हति अवश्यं रक्षति इति भावः अतः प्रकृते अपि पश्यन्तु वा इत्यनेनापि योगः अस्ति अथवा इत्यस्यापि योगः वर्तते न इत्यस्यापि योगः वर्तते अथवा इत्यनेन अव्ययेनापि योगः तत्र कृतः दृश्यते अतः त्वां माम् इत्यनयोः स्थाने त्वामा इति एतौ आदेशौ न भवतः त्वामौ द्वितीयायाः इत्यनेन एवं खलु इत्यादि व्याख्याता कथयति इत्यादि नाम अन्यानि अपि उदाहरणानि अत्र एवमेव अवगन्तव्यानि तत्र इत्यादि नाम अन्यानि अपि उदाहरति व्याख्याता कथयति कृष्णो मम हा प्रसीदति तत्र हा नास्ति ह अस्ति इति पादटिप्पणीकारेण उच्यते यतोहि तत्र प्रायः शोकसदृशे अर्थे हा इति प्रयुज्यते हा कृष्णा भक्तम् अथवा धिक् कृष्णा भक्तम् इति अग्रे पठिष्यते उदाहरणं तत्र च द्वितीया भवति तद्योगे एवं खलु अभितः परितः समया निकषा हा प्रतियोगेऽपि तदग्रे पठिष्यते अतः अत्र ह इत्येव युज्यते इति तत्र प्रतिपाद्यते अद्भुतार्थे ह इति नास्ति ह इति अस्ति इति पादटिप्पणीकारं मतं बालमनोरमायां तु ह इत्येव पाठः दृश्यते भवतु अस्तु कृष्णः मम ह अथवा ह प्रसीदति नाम नाम तत्र अद्भुत एव विषयः अस्य कृते कस्य कृते कृष्णस्य भक्तस्य कृते कृष्णो मम ह प्रसीदति तर्हि अत्रापि ह अथवा ह इत्यनेन योगः कृतः वर्तते अतः मम इत्यस्य स्थाने ते मया वेकवचने इत्यनेन मे इति आदेशः न भवति इति तदेव अग्रे कथेनास्ति व्याख्याता अद्भुतमिदम् इत्यर्थः अग्रे कथयति कृष्णो ममाह न प्रसीदति कृष्णः मम अह न प्रसीदति अत्र खेदः अस्ति अह इति खेदे अरे अहं तु तम् आह्वयामि तस्य भक्तिं करोमि तथापि मयि प्रसन्नतां न प्रकटयति इति खेदविषयः अत्र वर्तते सम्यक् अग्रे कथयति कृष्णो ममैव सेव्यः इति तत्र एव इति अस्ति यतोहि एव इत्यपि सूत्रे प्रकटितं सूत्रे परिगणितः शब्दः खलु अतः उच्यते कृष्णो मम एव सेव्यः नाम मया एव सेव्यः अत्रापि एव इति अस्ति
सम्यक्। अतः तद्योगे मम इत्यस्य स्थाने नाम मे इति आदेशः न भवति इति भावः। सम्यक्। ततः तर्हि इत्यादि इति मूले यदुक्तं नाम उदाहरणकथनवेलायां कथं त्वां मां वा न रक्षयेत् इत्यादि, तर्हि आदिशब्देन सूत्रस्य अन्यानि अपि उदाहरणानि यानि अत्र सम्भवन्ति तानि सर्वाणि अपि उक्तानि व्याख्यात्रा। अग्रे किञ्चित् कथयन्नस्ति कञ्चन विचारं। ननु न च वाह हैवैः इत्येव अस्तु, मास्तु युक्तग्रहणं। वा न वा? युक्तग्रहणं कुतः क्रियते? न च वाह हैः, न च वाह कथमस्ति? न च वाह हैवैः, एतावदेव सूत्रं भवतु। नाम एवं रीत्या तृतीयायाः अत्र श्रवणेन तत्र युक्तग्रहणस्य अर्थः लप्स्यते एव। युक्तशब्दः न प्रयुक्तः चेदपि अर्थः लप्स्यते एव। तर्हि एतैः युक्ते एतादृशः अर्थः कुतः आगच्छेत् इति चेत् कथयति अग्रे। वृद्धो योना इतिवत् तृतीयया एव तल्लाभात् इत्यतः तत्र वृद्धो योना तल्लक्षणश्चेदेव विशेषः इति किञ्चन सूत्रम्। सम्यक्। तत्र सूत्रकारः वस्तुतः तत्र किं विवक्षति इति चेत् वृद्धो योना सह अयं विचारः अग्रे कारकेषु अपि पठिष्यते। किञ्च वृद्धो योना इति सूत्रं तु अग्रे अस्माभिः समासप्रपञ्चने द्रक्ष्यते, तत्रापि एकशेषे तत्रैव ज्ञास्यते। तत्र तन्नाम यथा वृद्धो योना तल्लक्षणश्चेदेव विशेषः इत्यत्र सः इत्यस्य अप्रयोगे वृद्धो योना सः इति अनुक्त्वा वृद्धो योना तल्लक्षणश्चेदेव विशेषः इति साक्षात् तृतीया एव उपयुज्यते। तृतीयायाः प्रयोगद्वारा एव तत्र सहार्थोऽपि गम्यते। एवमेव वयमपि तादृशान् प्रयोगान् कुर्मः खलु। अहं मित्रेण सह गच्छामि, अहं मित्रेण गच्छामि इति उभयथा प्रयुज्यते। सः इति न प्रयुक्तश्चेदपि तत्र प्रयोगः सम्भवति। तद्वत् प्रकृतेपि न च वाह हैवैः इत्येव कथयति चेदपि युक्तार्थः लप्स्यते, तादृशप्रयोगपरिपाठी दृश्यते इति भावः। मया उक्तमेव अस्य विचारस्य इतोपि स्पष्टता वृद्धो योना तल्लक्षणश्चेदेव विशेषः इति सूत्रपठनानन्तरं किञ्च नाम अथवा सामान्यतया तस्य पूर्वज्ञानं भवेत्। अपि च तत्र सहयुक्ते प्रधाने इति सूत्रपठनवेलायां कारकेषु बोधः भविष्यति। सम्यक्। ततः अग्रे उच्यते युक्तग्रहणादिति, नाम इदम् आक्षिप्तं खलु किं वृद्धो योना इत्यादिवत् तृतीयया एव तल्लाभात्, तथापि युक्तग्रहणं कृतं खलु। किमर्थम् अतिरिक्तं कार्यं तु सूत्रकारः न करोति? यथा वृद्धो योना तल्लक्षणश्चेदेव विशेषः इत्यत्र साः इति कथने गौरवम् अनुभवति, यतोहि तस्य अप्रयोगः अस्ति चेदपि तस्य अर्थः तत्र तृतीया प्रयोगसामर्थ्यादेव स्फुटः भवति। एवं प्रकृतेपि युक्तग्रहणं न कृतं चेदपि तस्य अर्थः युक्तार्थः नाम एतैः युक्तस्य वा अथवा एतैः युक्ते तत्र एते आदेशाः न भवन्ति।
मानावादयः आदेशाः न भवन्ति इति अर्थः अत्रापि प्राप्तुं शक्यते स्म एव खलु। तथापि प्रकृते युक्तग्रहणं कृतवान्, किमर्थम् एतावत् गौरवं? तर्हि निश्चयेन अत्र कश्चन सिद्धान्तः विवक्षितः वर्तते। इति कः सिद्धान्तः? तद् अग्रे उच्यमानम् अस्ति। कथयति युक्तग्रहणादिति। तत्र मूले उक्तवान् खलु, युक्तग्रहणात् साक्षात् योगे अयं निषेधः इति। नाम साक्षात् रूपेण यदा चादयः एते प्रयुक्ताः भवन्ति वाक्ये, साक्षात् अनयोः साक्षात् एतेषां श्रवणं भवेत् जायमानम्, एवं खलु वाक्ये। तदा एव तत्र अस्माभिः नाम अयं निषेधः तत्र प्रवर्तनीयः, न च वाहाहैव युक्ते इति। कथयति यत्र चाद्यर्थैः समुच्चयादिभिः, नाम तदेव चादयः ये वर्तन्ते समुच्चयादिषु अर्थेषु ये उक्ताः, युष्मदस्मदर्थयोः साक्षात् अन्वयः, नाम साक्षात् यत्र अन्वयः नाम सम्बन्धः वर्तते, युक्तग्रहणात् साक्षात् योगे अयं निषेधः, तस्य अयमर्थः क्रियमाणः वर्तते। नाम युष्मदस्मदर्थयोः किं कथयति समुच्चयादि नाम चाद्यर्थैः समुच्चयादिभिः, नाम चादयः ये पठिताः सूत्रे इति तैः युष्मदस्मदर्थयोः साक्षात् अन्वयः, नाम युष्मदस्मदयोः साक्षात् सम्बन्धः भवति, तत्रैव अयं निषेधः इत्यर्थः। यथा उदाहरणानि दृष्टानि एव, तत्र साक्षात् सम्बन्धः वर्तते, अतः तत्र एव अयं निषेधः प्रवर्तते। सम्यक् अग्रे कथयति हरो हरिश्च मे स्वामी, तदेव अग्रे कथयति उपरि मूले पश्यन्तु परम्परासम्बन्धे त्वादेशः स्यादेव, नाम यत्र तु परम्परया सम्बन्धः वर्तते एतैः सह, कैः चादिभिः सह, तत्र तु आदेशः भवत्येव स्यादेव इति, एवं खलु। अतः तत्र कथयति तत्र उदाहरति, नाम कथं परम्परासम्बन्धः भवति, कीदृशं तत् उदाहरणं भवति, तादृशम् उदाहरणम् उपस्थापयति। किं कथयति हरो हरिश्च मे स्वामी इति कथयति। अत्र च शब्दस्य हरिहरयोः वाक्यं किमस्ति, हरो हरिश्च मे स्वामी, नाम च शब्दः यः वर्तते तस्य हरिहरयोः साक्षात् अन्वयः। अत्र मम टीकायां हरिहरयोः एतदनन्तरं पूर्णविरामः दृश्यते, प्रायः तस्य पूर्णविरामस्य अत्र सङ्गतिः नास्ति इति अहं चिन्तयामि। अतः तदेकवारं तस्य उपरि गोलाकारं स्थापयामः यदि अङ्कन्या, तर्हि वाक्यस्य पूर्णतया अर्थावगमने स्पष्टता स्यात्, सरलता स्यात्। एतस्य पूर्णविरामस्य अत्र अस्तित्वं नास्ति इति सद्यः चिन्तयामः। भवतु, अस्माभिः अवगम्यमानं किं वर्तते, नाम हरो हरिश्च मे स्वामी इत्यत्र च इत्यस्य युष्मच्छब्देन सह कथं परम्परासम्बन्धः भवति। हरो हरिश्च इत्यत्र च इति यः वर्तते तस्य सम्बन्धः वस्तुतः हरेण हरिणा च वर्तते। युष्मत् शब्दः अपि तस्मिन् वाक्ये वर्तते, कः, मे इति। तेन सह अपि सम्बन्धः वर्तते, परन्तु परम्परया वर्तते, साक्षात् सम्बन्धः नास्ति। तदेव कथयन्नस्ति व्याख्याता, कथयति अत्र च शब्दस्य हरिहरयोः, नाम च शब्दः यः वर्तते तस्य हरिहरयोः साक्षात् अन्वयः, नाम हरिः यः वर्तते तस्मिन्, हरः यः वर्तते तस्मिन्, हरिश्च यः वर्तते तस्मिन् साक्षात् अन्वयः नाम सम्बन्धः वर्तते।
तेन आभ्याम् उभाभ्यां च इत्यस्य साक्षात् सम्बन्धः वर्तते। कथयति अन्वयः समुच्चितयोः हरिहरयोः स्वामी इत्यत्र अन्वयः। एवं खलु स्वामी इत्यस्य मे इत्यनेन अन्वयः। कथयति पुनः पठामः। अत्र च शब्दस्य हरिहरयोः साक्षादन्वयः समुच्चितयोः हरिहरयोः स्वामी इत्यत्र अन्वयः। आम् सत्यम्। अत्र एकः चकारः योजनीयः वा इति मम भाति वाक्ये, तदा स्पष्टता स्यात्। कथं वदामि पश्यन्तु अवधानेन। अत्र च शब्दस्य हरिहरयोः साक्षादन्वयः, ततः अपेक्षितं चेत् अर्धविरामः स्थापयितुं शक्यते, अथवा अग्रे समुच्चितयोः हरिहरयोः च स्वामी इत्यत्र अन्वयः। एवमत्र वक्तव्यम् इति मम भाति। तेन वाक्यं स्पष्टतां प्रति गच्छति। एवं खलु द्वयोः अपि हरिहरयोः समुच्चितयोः क्व अन्वयः? स्वामी इति पदे अन्वयः। सम्यक् पश्यन्तु। च इत्यस्य अन्वयः हरौ हरे हरौ च। च इत्यस्य सम्बन्धः हरेण हरिणा च, एवं वा वक्तुम् अवगन्तुं शक्यते। एवं खलु हरिहरयोः उभयोः अपि सम्बन्धः स्वामिनि, नाम स्वामी इति पदे स्वामी इत्यत्र अन्वयः। सम्यक्। अग्रे स्वामी इत्यस्य मे इत्यनेन अन्वयः। स्वामी यः वर्तते तस्य मे इत्यनेन सह अन्वयः, अथवा मे इत्यत्र अन्वयः, अथवा मे इत्यनेन सम्बन्धः। परम्परया सम्बन्धः लब्धः खलु। नाम साक्षात् च इत्यस्य युष्मच्छब्देन सह सम्बन्धः नास्ति, परम्परया। आदौ चकारः हरिहराभ्यां सम्बन्धः स्थापयति, हरिहरौ स्वामी इति पदेन सम्बन्धं स्थापयतः स्वामी इति नाम पदानि स्वामी इत्यस्य सम्बन्धः मे इत्यनेन सह वर्तते। अन्ततः नाम परतः गत्वा एवं परम्परया अत्र मे इत्यनेन सह अपि सम्बन्धः वर्तते च इत्यस्य, तथापि परम्परया वर्तते, साक्षात् अयं सम्बन्धः नास्ति इति अवधेयम्। सम्यक्। कथयति ततश्च च शब्दस्य अस्मच्छब्देन नाम च शब्दः यः वर्तते तस्य अस्मच्छब्देन नाम अस्मत् इत्यनेन शब्देन साक्षात् अन्वयाभावात् मे आदेशस्य निषेधः न इति भावः। साक्षात् सम्बन्धः नास्ति इति कृत्वा मे इति यः आदेशः तस्य अत्र न चवाः हैव युक्ते इत्यनेन सूत्रेण निषेधः न प्रवर्तते। अर्थात् मम इत्यस्य स्थाने मे इति आदेशः तत्र भवत्येव इति भावः। एवं खलु इत्यस्ति अत्र विशेषः। अयञ्च अर्थः, एतावान् अर्थः कुतः लब्धः इति चेत् न च वाः हैव युक्ते इति सूत्रे युक्तग्रहणसामर्थ्यात् लब्धः। एवं खलु तर्हि अयं कश्चन विशेषः अत्र भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे च सूत्रं वर्तते पश्यार्थैश्चानालोचने इति। अस्य सूत्रस्य पदपरिचयः ज्ञेयः सर्वादौ। तत्र पश्यार्थैः इति एकं पदं भवति।
तृतीया बहुवचनान्तं नाम तृतीया विभक्तेः बहुवचनान्तम् इदं भवति। तत्र विग्रहः अपि वक्ष्यते। ततश्च द्वितीयं पदं भवति च इति, तत् अव्ययं भवति। तृतीयं पदं भवति अनालोचने इति। न आलोचनम्, अनालोचनम्। सम्यक्। अत्र न आलोचनम् अनालोचनं तस्मिन् अनालोचने एवं रीत्या सप्तम्यन्ततया तत्र इदम् उच्यते। सम्यक्। ततः पश्यार्थैः इत्यस्य विग्रहः तत्र कर्तव्यः वर्तते। व्याख्यात्रा स्वयं तस्य विग्रहः उच्यमानः वर्तते मूलतः। अनालोचने इत्यत्र तु विग्रहे क्लेशः नास्ति, यद्यपि पश्यार्थैः इत्यत्रापि क्लेशो नास्ति, परन्तु अनालोचने नाम न आलोचनम् अनालोचनम् एवं खलु, न तत्पुरुषः वक्तुं शक्यः खलु। आलोचनं च किं भवति तत्सर्वम् अग्रे द्रक्ष्यामः। व्याख्याता कदाचित् कथयेत् अस्मिन् विषये। अस्तु, व्याख्याक्रमम् अधुना आश्रयेण विग्रहानन्तरं किं किम् अनुवर्तते इत्यपि पश्यामः। कथयति दर्शनं पश्यः। एकं तु क्रियापदं भवति पश्य, पश्य मृगो धावति इति, लोटे मध्यमपुरुषे एकवचने। तन्न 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 इदं नामपदं भवति, नाम प्रातिपदिकात् अत्र सुविभक्तौ परतः पश्यः इति पदं सिद्ध्यति, सुबन्तं पदं। सम्यक्। तर्हि दर्शनं नाम किं? दर्शनं नाम नैव, पश्यः नाम किं? पश्यः नाम दर्शनम्। अतः एव तत्र कथयन् अस्ति दर्शनं पश्यः। सम्यक्। अग्रे कथयति दृशिरप्रेक्षणे इत्यस्मात् अतएव निपातनात् भावे शप्रत्ययः इति। नाम वस्तुतः प्रकृते तत्र अत्र भावशप्रत्ययविधायकं सूत्रं नास्ति किमपि कृत्सु यदि पठामः। कस्मात्? दृशिरप्रेक्षणे इत्यस्मात् धातोः। प्रकृते पश्यार्थैश्चानालोचने इत्यत्र निपातनवशादेव तत्र भावे शप्रत्ययः भवति इति भावः। दर्शनं यथा भावे ल्युट् वर्तते, तद्वत् अत्रापि दृशधातोः भावार्थकः शप्रत्ययः भवति। का स्थितिः जायते? दृशिर् इति धातुः भवति, तत्र इर् इत्यस्य इति संज्ञा भवति। दृश् किञ्च श इत्यस्य अवशिष्यते। सम्यक्। तदनन्तरं कथयति पाघ्रः इति पश्यादेशः, पाघ्रात्मास्थामना इत्यादि सूत्रमग्रे पठिष्यते। तेन सूत्रेण दृश् इत्यस्य स्थाने पश्य इति आदेशो भवति। सम्यक्। अतः तत्र पश्य एवं खलु, पररूपं कर्तव्यं पश्य इति सिद्धं भवति वा न वा? अग्रे कथयति पश्यः दर्शनं। नाम इदानीं विग्रहं कथयन् अस्ति, सर्वमपि बोधयित्वा ततः अनन्तरं नाम पश्यशब्दस्य अर्थं व्युत्पत्तिं च कथयित्वा अधुना विग्रहं कथयन् अस्ति। अयं च यः विग्रहः वर्तते, इतः आरभ्य सूत्रस्य अस्य पठनं वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। अत्र एव वयम् अधुना मङ्गलं कुर्मः। सम्यक्। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य
अस्माकं क्रमे तत्र एषः 54तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।